श्रीगुरुभ्यो नमः। हरिः ॐ। परं मृत्यो अनुपरे हि पन्थायस्ते स्व इतरो देवयानात् चक्षुष्मते शृण्वते ते ब्रवीमिमानः प्रजाम्रीरिषो मोतवीरान् मृत्योः पतयोपयन्तो यदैतद्राघीय आयुः प्रतरं दधानाः आप्यायमानाः प्रजया धनेन शुद्धाः पूता भवत यज्ञियासः इमे जीवा विमृतैराववृत्रन्न भूद्भद्रा देवहूतिर्नो अद्य प्राञ्चो अगामनृतजेहसा यद्राघीय आयुः प्रतरं दधानाः इमं जीवेभ्यः परिधिं दधामि महिषान्नुगादपारो अर्थामेतं शतं जीवन्तु शरदः पुरुचिरन्तर्मृत्युं दधतां पर्वतेन। हरिः ॐ।